මේ වීඩියෝව ඔබට බලන්න සැලැස්රු විශ්වයට ස්තුතියි කියන්න. මේ විෂ්ණු මන්ත්‍රය අහන ඔබේ සියලුම මුදල් ප්‍රශ්න ඉතා ඉක්මනින් විසඳෙනවා ඒකාන්තයි. අයියෝ මං කොච්චර මහන්සි වුණාද සල්ලි හම්බ කරන්න. ඒත් ඒ මහන්සිය අඩු වෙන්නත් කලින් සල්ලි ටික නම් වියදම් වුණා. ඔයාට මෙහෙම හිතුන දවස් කොච්චරනම් තියෙනවද? ඉතින් එහෙමයි කියලා මේකට විසඳුමක් හොයන්න ඕනේ නැද්ද? නිකන් බලාගෙන හිටියා කියලා නම් කොහොමත් හරියන්නේ නැහැ. ඔයාගේ උත්සාහය තමයි මූලිකම දේ මේ ජීවිතෙන් ගොඩ එන්න. ඒ වගේ උත්සාහවන්ත, ධෛර්යවන්ත අයට තමයි මන්ත්‍රයක උනත් ප්‍රතිඵලයක් ලැබෙන්නේ. ඒ වගේම ඔයාගේ ග්‍රහචාරයේ දැන් පවතින ජීවිතයට යම් ආකාරයක බලපෑමක් කරනවා. සමහර වෙලාවට ඔයා මොනතරම් මහන්සි වෙලා වැඩ කරත් ඔයාට අලාභ වෙන, පාඩු වෙන දින සති මාස ඕන තරම් ඇති. ඉතින් මෙන්න මේ වගේ ඔයාට පාලනය කරන්න බැරි දේවල් අපට බාර දෙන්න. සමහර විට ඔයාට බලපාපු ග්‍රහ දෝෂයක් නිසා හරි අමනුෂ්‍ය බලපෑමක් නිසා හරි ඔයාගේ දියුණුව වැළකීලා තියෙනවා නම් ඒකට කරන්න ඕන ග්‍රහ පූජාවන් තියෙනවා. ඉතින් හරිම විදියට ඒ කටයුතු ටික කරලා මෙන්න මේ මුදල් ආකර්ෂණ යන්ත්‍රය පළඳිනවා නම් ඔයාගේ ප්‍රශ්න වලින් 90%ක්ම විසඳ ගන්න පුළුවන්. එහෙම අවශ්‍ය කෙනෙක් ඉන්නවා නම් 074යි 022යි 0600 අංකයට ඇමතුමක් ලබා දෙන්නට පුළුවන්. ඉතින් ඒ වගේම අද රැගෙන ආපු මන්ත්‍රය ශ්‍රවණය කිරීමත් ඉතා වැදගත්. ඒකට හේතුව තමයි Tamanට නොමැති වාසනා බලයන් පවා මේ මන්ත්‍රය අහන කෙනෙක්ට ලැබීම. ඒකට ඔයාට මහා අමාරු දේවල් කරන්න නැහැ. හරියට මන්ත්‍රය ඉවර වෙනකම් මැසීම හොඳටම ප්‍රමාණවත්. මේ මන්ත්‍රය අහන අතරවාරයේ නිරතුරුවම ඔයාගේ ඔළුවට වද දෙන ප්‍රශ්නය දෙවියන්ට බාර කරන්න. සියලු ලෝවැසියන්ගේ ආශිර්වාදය ලැබේවා කියලා ඔයාගේ ගැටලුව කමෙන්ට් කරන්න අමතක කරන්න එපා. ඒ වගේම අතිඋතුම් විෂ්ණු දෙවියන්ගේ ආශිර්වාදය ඔයාට ලැබේවා කියලා මේ බලකතු වීඩියෝවට ලයික් කරන්න. ඒ වගේම ඔයාට තවමත් මන්ත්‍ර channel එක subscribe කරන්න බැරි වුණ කෙනෙක් නම් දැන්ම subscribe කරලා දිගටම අපිත් එක්ක මේ වගේ වැදගත් වීඩියෝ නරඹන්න එකතු වෙන්න කියලා ආරාධනා කර සිටිනවා. එසේනම් පහසු ඉරියව්වකින් සිට මෙම මන්ත්‍රය ශ්‍රවණය කිරීමට ආරම්භ කරන්න. අථ ශ්‍රී රාම භුජංග ප්‍රයාත ස්තෝත්‍රම් විශුද්ධම් පරම් සච්චිදානන්ද රූපම් ගුණාධාරමාධාරහීනම් වරේණ්‍යම් මහාන්තම් විභාන්තං ගුහාන්තං ගුණාන්තං සුඛාන්තං ස්වයං ධාම රාමං ප්‍රපද්යේ शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महीशं प्रपद्ये यदा वर्णयत् कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्यां तदेकं परं तारकब्रह्मरूपं भजेऽहं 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 भजेऽहम् महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशं सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहम् क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखला चारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदच्चञ्चरीमञ्जरीलोलमालम् लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटिररत्न
रत्नस्फुरत्कान्तिनीराजनाराधिताङ्घ्रिम् पुरः प्राञ्जलीनाञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं सदा रामचन्द्रं त्वदन्यन्न मन्ये न मन्ये यदा मत्समीपं कृतान्तः समेत्य प्रचण्डप्रकोपैर्भटैर्भीषयेन्मां तदाविष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणम् निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकेयीनन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमान स्वभक्ताग्रगण्यैः कपीशैर्महीशैरनीकैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्त्वीश राम प्रसीद प्रसाधि प्रकाशं प्रभो माम् त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यन्न मन्ये यतो भूदमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरं च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिलापि त्वदङ्घ्रिक्षमासङ्गिरेणु प्रसादाधिचैतन्यमाधत्त राम नरस्त्वत्पदद्वन्द्वसेवा विधानात् सुचैतन्यमेतीति किं चित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतोऽन्ते स पुण्यः स गण्यः शरण्यो ममायं नरो वेदयो देवचूडामणिं त्वां सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम प्रचण्ड प्रताप प्रभावाभिभूत प्रभूतारिवीर
प्रभो रामचन्द्र बलन्ते कथं वर्ण्यतेतीव बाल्ये यतो खण्डिचण्डीश कोदण्डदण्डः दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्थरक्षो गणेशं भवन्तं विना रामवीरो नरो वासुरो वामरो वा जयेत् कस्त्रिलोक्याम् सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतन्नितान्तम् सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्नन्वहं नन्वहं नैव मृत्योर्बिभेमि प्रसादादसादात्तवैव असीता समेतैरकोदण्डभूषैरसौमित्रिवन्द्यैरचण्डप्रतापैरलङ्केशकालैरसुग्रीवमित्रैररामाभिधेयैरलं दैवतैर्नः अवीरासनस्थैरचिन्मुद्रिकाढ्यैरभक्ताञ्जनेयादितत्त्वप्रकाशैरमन्दारमूलैरमन्दारमालैररामाभिधेयैरलं दैवतैर्नः असिन्धुप्रकोपैरवन्द्यप्रतापैरबन्धु प्रयाणैरमन्दस्मिताढ्यैरदण्डप्रवासैरखण्डप्रबोधैररामाभिधेयैरलं दैवतैर्नः हरे राम सीतापते रावणारे खरारे मुरारे सुरारे परेति लपन्तन्नयन्तं सदा कालमेवं समालोकया शेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयी नन्दनेड्य नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा रामचन्द्र प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाल प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यं पठन् सन्ततं चिन्तयन् स्वान्तरङ्गे स एव स्वयं रामचन्द्रः स धन्यः इति श्रीमच्छङ्करभगवत्पादविरचितं श्रीरामभुजङ्गप्रयातस्तोत्रम् अथ श्रीरामभुजङ्गप्रयातस्तोत्रम् विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रपद्ये शिवं नित्यं
नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महीशं प्रपद्ये। यदा वर्णयत् कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्यां तदेकं परं तारकब्रह्मरूपं भजेऽहं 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 भजेऽहम्। महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशं सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहम्। क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखला चारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदच्चञ्चरीमञ्जरीलोलमालम् लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटिररत्नस्फुरत्कान्तिनीराजनाराधिताङ्घ्रिं पुरः प्राञ्जलीनाञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्यन्न मन्ये न मन्ये न मन्ये। यदा मत्समीपं कृतान्तः समेत्य प्रचण्ड प्रकोपैर्भटैर्भीषयेन्मां तदाविष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणम्। निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकयी नन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमान। स्वभक्ताग्रगण्यैः कपीशैर्महीशैरनीकैरनेकैश्च राम प्रसीद। नमस्ते नमोऽस्त्वीश राम प्रसीद प्रसाधि प्रसाधि प्रकाशं प्रभो माम्। त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये। यतो भूदमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरं च। नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं। नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं। नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं। नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय। नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे।
नमस्ते नमस्ते समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिलापित्वदङ्घ्रिक्षमासङ्गिरेणु प्रसादाधिचैतन्यमाधत्तराम नरस्त्वत्पदद्वन्द्वसेवाविधानात् सुचैतन्यमेतीति किं चित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतोऽन्ते स पुण्यः स गण्यः शरण्यो ममायं नरो वेदयो देवचूडामणिं त्वां सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम प्रचण्ड प्रताप प्रभावाभिभूत प्रभूतारिवीर प्रभो रामचन्द्र बलन्ते कथं वर्ण्यतेतीव बाल्ये यतो खण्डिचण्डीश कोदण्डदण्डः दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्थरक्षो गणेशं भवन्तं विना रामवीरो नरो वासुरो वामरो वा जयेत् कस्त्रिलोक्याम् सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतन्नितान्तम् सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्नन्वहं नन्वहं नैव मृत्योर्बिभेमि प्रसादादसादात्तवैव असीता समेतैरकोदण्डभूषैरसौमित्रिवन्द्यैरचण्डप्रतापैरलङ्केशकालैरसुग्रीवमित्रैररामाभिधेयैरलं दैवतैर्नः अवीरासनस्थैरचिन्मुद्रिकाढ्यैरभक्ताञ्जनेयादितत्त्वप्रकाशैरमन्दारमूलैरमन्दारमालैररामाभिधेयैरलं दैवतैर्नः असिन्धुप्रकोपैरवन्द्यप्रतापैरबन्धु प्रयाणैरमन्दस्मिताढ्यैरदण्डप्रवासैरखण्डप्रबोधैररामाभिधेयैरलं दैवतैर्नः हरे राम सीतापते रावणारे खरारे मुरारे सुरारे परेति लपन्तन्नयन्तं सदा कालमेवं समालोकया शेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयीनन्दनेड्य नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा रामचन्द्र प्रसीद प्रसीद
प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाल प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यं पठन् सन्ततं चिन्तयन् स्वान्तरङ्गे स एव स्वयं रामचन्द्रः स धन्यः। इति श्रीमच्छङ्करभगवत्पादविरचितं श्रीरामभुजङ्गप्रयातस्तोत्रम्। अथ श्रीरामभुजङ्गप्रयातस्तोत्रम्। विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रपद्ये। शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महीशं प्रपद्ये। यदा वर्णयत् कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्यां तदेकं परं तारकब्रह्मरूपं भजेऽहं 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 भजेऽहम्। महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशं सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहम्। क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखला चारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदच्चञ्चरीमञ्जरीलोलमालम् लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटिररत्नस्फुरत्कान्तिनीराजनाराधिताङ्घ्रिं पुरः प्राञ्जलीनाञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्यन्न मन्ये न मन्ये न मन्ये। यदा मत्समीपं कृतान्तः समेत्य प्रचण्ड प्रकोपैर्भटैर्भीषयेन्मां तदाविष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणम्। निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकेयीनन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमान। स्वभक्ताग्रगण्यैः कपीशैर्महीशैरनीकैरनेकैश्च राम प्रसीद। नमस्ते नमोऽस्त्वीश राम प्रसीद प्रसाधि प्रसाधि प्रकाशं प्रभो माम्।
त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये यतो भूतमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरं च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्तप्रपञ्च प्रभोग प्रयोग प्रमाण प्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिलापि त्वदङ्घ्रिक्षमासङ्गिरेणु प्रसादाधिचैतन्यमाधत् राम नरस्त्वत्पदद्वन्द्वसेवा विधानात् सुचैतन्यमेतीति किं चित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतोऽन्ते स पुण्यः स गण्यः शरण्यो ममायं नरो वेदयो देवचूडामणिं त्वां सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम प्रचण्ड प्रताप प्रभावाभिभूत प्रभूतारिवीर प्रभो रामचन्द्र बलन्ते कथं वर्ण्यतेतीव बाल्ये यतो खण्डिचण्डीश कोदण्डदण्डः दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्थरक्षो गणेशम्